नमो नमः सर्वेभ्यः। सम्भाषणस्य भिन्नभिन्नदिनेषु एकामेव कथा एका एव कथा कथं वदनीया तस्य विषये एतत् चलच्चित्रमस्ति। गते 3 चलच्चित्रेषु वयं प्रथमे दिने एका एव कथा कथं वदनीया, द्वितीये दिने कथं वदनीया, तृतीये दिने कथं वदनीया तस्य चलच्चित्रणं वयं कृतवन्तः। अधुना चतुर्थदिनमस्ति। सम्भाषणशिबिरस्य चतुर्थ दिनस्य बिन्दुं स्वीकृत्य वयं कथायाः कथनं कुर्मः। एकः शशकः आसीत्। एकः शशकः आसीत्। सः बहु चपलः आसीत्। एकः कच्छपः आसीत्। सः कच्छपः शशकम् उक्तवान्। कच्छपः शशकम् उक्तवान्। किम् उक्तवान्? मम पृष्ठे बहु भारः अस्ति। मम पृष्ठे बहु भारः अस्ति, अतः अहं मन्दं मन्दं चलामि। अतः अहं मन्दं मन्दं चलामि। शशकः उक्तवान्, स्पर्धां करोमि। पर्वततः नदीपर्यन्तं गच्छामि। पर्वततः नदीपर्यन्तं गच्छामि। भवान् चलतु। यथा अहं धावामि तथा भवान् न धावति। यथा अहं धावामि तथा भवान् न धावति। अतः अहं विजयी भवामि एव। अतः अहं विजयी भवामि एव। शशकः कच्छपस्य मित्रम् आसीत्। अतः कच्छपः मित्रस्य कृते स्पर्धां कृतवान्। कच्छपः शशकस्य कृते स्पर्धां कृतवान्। सः चिन्तितवान्। कच्छपः चिन्तितवान्। किं चिन्तितवान्? यदि अहं विजयी भवामि तर्हि उत्तमं। यदि मम मित्रं विजयी भवति तर्हि उत्तमम् इति कच्छपस्य चिन्तनम् आसीत्। कच्छपः चलितवान्। शशकः धावितवान्। कच्छपः चलितवान्। शशकः धावितवान्। शशकः दृष्टवान् कच्छपः मन्दं मन्दं चलति। सः वृक्षस्य अधः निद्रां कृतवान्। कच्छपः दृष्टवान् शशकः निद्रां करोति। कच्छपः मन्दं मन्दं चलितवान्। कच्छपः मन्दं चलितवान्। शशकः उत्थितवान्। शशकः कच्छपं न दृष्टवान्। अतः पुनः धावितवान्। किन्तु कच्छपः गन्तव्यनदीपर्यन्तं गतवान्। अतः कच्छपः एव विजयी भूतवान्। एषा एव कथा चतुर्थे दिने कथं वक्तव्या तस्य एतत् चलच्चित्रमासीत्। पञ्चमे दिने कथं वदनीया तस्य विषये पुनः एकवारं चलच्चित्रणं करिष्यामः। धन्यवादः।